अंगं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीतानि गतागतानि मालादृशोर्मधुकरिव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविर्विशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदर सहोदरमिन्दिरायाः आमिलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्द निमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनीकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजितः श्रितः कौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति तडिरङ्गनेव मातुः समस्तजगता महनीयमूर्तिर्भद्राणि मे दिशन्तु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमातिनी मन्मथेन मय्यात्पतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशो विषण्णे दुष्कर्म पनीयचिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते पुष्टिः प्रहृष्टकमलोदरदीप्तिरीष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायः गीर्देवतेति गरुडध्वजस्तुन्दरीति शाकम्भरिति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनेकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदा सन्तनोति वचनाङ्गमानसैः सत्त्वां मुरारीहृदयेश्वरीं भजे सर्सीजनिलये सरोजहस्ते धवलतमां शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे
त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्दिस्तिभिः कनककुम्भमुखावसृष्ट स्वनि विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकादिनाथगृहिणीं मृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्तु ये स्तुतिभिर्मुभिर्वह्नम् त्रयीमयीं त्रिभुवनमातरं रमां गुणादिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः।